श्रीमद्भागवतं मून्रावद् स्कन्धं नालावद् अध्यायम्। अथ चतुर्थोऽध्यायः। उद्धव उवाच। अथ ते ददनुज्ञाता भुक्त्वा पीत्वा च वारुणीं तया विभ्रंशितज्ञानात् दुरुक्तैर्मर्मपस्पृशुः। तेषामैरेयदोषेण विषमीकृतचेतसां निम्लोचतिरवावासीद् वेणुनामिव मर्दनम्। भगवान् स्वात्ममायाया गतिं तामवलोक्य सः सरस्वतीम् उपस्पृश्य वृक्षमूलम् उभाविशत्। अहं क्षोक्तो भगवता प्रपन्नार्ति हरेणः बदरीं त्वं प्रयाहीति स्वकुलं संजिहीषुणा। अथापि तदभिप्रेतं जानन्नगमरिन्दम पृष्ठतोऽन्वगमं भर्तुः पादविश्लेषणाक्षमः। अद्राक्षामेकमासीनं विचिन्वन्दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतम् अकेतनं श्यामावदातं विरजं प्रशान्तारुणलोचनं दोर्भिश्चतुर्भिर्विदितं पीतकौशाम्बरेण च वामवूरावधिष्ठित्य दक्षिणाङ्घ्रिसरोरुहम् अपाश्रितात्मकास्वद्धम् अकृशं त्यक्तपिप्पलम् तस्मिन् महाभागवतो द्वैपायन सुकृत्सखा लोकान् अनुचरन् सिद्ध आससादयदृच्छया। तस्यानुरक्तस्य मुनेर्मुकुन्द प्रमोदाभावनदकन्दरस्य आशृण्वतो मामनुरागहास समीक्षया विश्रमयन्नुवाच। श्रीभगवानुवाच। वेदाहमन्तर्मनसीप्सितं ते ददामि यद्दुरवाप्पमन्यैः सात्रे पुरा विश्वसृजां वसूनां मन्सिद्धिकामेन वसो त्वयेष्टः स एष शादोच्चरमो भवानाम् आसादितस्ते मदनुग्रहो यत् यन्मां नृलोकान् रघवुत्सृजन्तं दिश्यादतृष्वान् विसदानुवृत्त्या पुरा मया प्रोक्तमजायनाभ्ये पद्मे निषण्णाय ममादिसर्गे ज्ञानं परमन्महिमावभासं यत्सूरयो भागवतं वदन्ति इत्यादृतोक्तपरमस्य पुंसः प्रदीक्षणार्नुग्रहभाजनोऽहम् स्नेहोत्तरो मास्खलिताक्षरस्तं मुञ्चञ्चु च प्राञ्जलिराबभाषे कोऽन्वीक्षते पादसरोजभाजां सुदुर्लभोत्तेषु चतुर्षभीः तथापि नाहं प्रवृणोमि भूमन् भवत्पदाम्बोजनिषेवनोत्सुकः कर्माण्यनेकस्य भवो भवस्यते दुर्गाश्रयोद्धारि भयात् पलायनं कालात्मनो यत्प्रमदायुताश्रयः स्वात्मनृते किध्यति दीर्विधामिह मन्त्रेषु मां वा उपहूय यत्त्वमकुण्ठिताकण्ठ सदात्मबोधः पृच्छे प्रभो मुग्ध इव प्रमत्तस्तन्नो मनो मोहयतीव देव ज्ञानं परं स्वात्मरः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम् अपि क्षमं नो ग्रहणाय भर्तर्वाताञ्जसा यद्वृजिनं तरेम इत्यावेदितहार्दाय मह्यं स भगवान् परः
आदिदेशारविन्दाक्ष आत्मनः परमां स्थितिम् स एवमाराधितवादतीर्थाब्दतिदत्वात्मविबोधमार्गः प्रणम्य पादो परिवृद्ध्य देवं इहागतोऽहं विरहातुरात्मा सोऽहं तद्दर्शनाह्लादवियोगार्तियुत प्रभो गमिष्यदयितं तस्य बदर्याश्रममण्डलम् यत्र नारायणो देवो नरश्च भगवान् ऋषिः मृदुतीव्रं तपो दीर्घं ते पाते लोकभावनौ श्रीशुक उवाच इत्युद्धवादुपाकर्ण्य सुहृदां दुःसहं वदम् ज्ञानेनाशमयक्षक्ता शोकमुत्पदितं बुधः स तं महाभागवतं रजन्तं कौरवर्षभः विश्वं बाधाभ्यदत्तेदं मुख्यं कृष्णपरिग्रहे विदुर उवाच ज्ञानं परं स्वात्माह प्रकाशं यदाह योगेश्वर ईश्वरस्ते वक्तुं भवान्नो हति यद्धि विष्णोः भृत्या स्वबुद्ध्यार्थकृतः शरन्ति उद्धव उवाच ननु ते तत्त्वसम्राध्य ऋषिकौशारवोऽन्ति मे साक्षात् भगवतातिष्ठो मर्त्यलोकं जिहासता श्रीशुक उवाच इति सह विदुरेण विश्वमूर्तेर्गुणकथया सुधया प्लावितोरुतापः क्षणमिव पुलिने यमस्व सुस्तां समुक्षित औपगविर्निशां तदोघात् राजोवाच निधनम् उपगतेषु वृष्णिभोजेष्वधिरतयूतपयूतपेषु मुख्यः स तु कथमवशिष्ट उद्धवो यतु दरिरपि तत्यज आकृतिं त्रयदीशः श्रीशुक उवाच ब्रह्मशापापदेशेन कालेनामोघवाञ्छितः संहृत्य स्वकुलं नूनं त्यक्ष्यन् देहमचिन्तयत् अस्माल्लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हद्युद्धव एवाद्धा साम्प्रत्यात्मवतां वरः नोद्धावोऽन्वपि मन्यूनो यद्गुणैर्नार्दितप्रभुः अतो मद्वयुनं लोकं ग्राहयन्निगतिष्ठतो एवं त्रिलोकगुरुणा सन्दिष्टशब्दयोनिना पदर्याश्रममासाद्य हरिमीजे समाधिना विदुरोऽभ्युद्धवा श्रुत्वा कृष्णस्य परमात्मनः क्रीडयोपातदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विक्लवात्मनाम् आत्मानं च कुरु श्रेष्ठ कृष्णेन मनसेक्षितं ध्यायन् गते भागवते रुरोध प्रेम विह्वलः कालिन्द्या कदिभिः सिद्ध अहोभिर्भरदर्षभः प्रापद्यत स्वसरितं यत्र मेत्रासुतो मुनिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे चतुर्थोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरुनाथ महाराज की जय।